श्री शनि स्तोत्रम्। ओम शनैश्चरः स्वधाकारी छायाभूः सूर्यनंदनः मार्तंडजो यमः शौरिः पंगुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च सूर्यपुत्रः शनिः श्यामो मंदो मंदः शनैश्चरः छायागर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः। एतानि शनिनामानि यः पठेत् प्रियतो नरः तस्याष्टम गतोऽप्येष भवेदेकादशस्थवात्। शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजं। प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनैस्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम्। श्रीराहुस्तोत्रम्। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहं नमस्ते सर्वभक्षाय घोररूपाय वै नमः। त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः मर्त्यलोके भवान् प्रीतः संसारजनतारकः। कूटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशाद्भस्मी भवन्ति क्षणमात्रकम्। धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः क्रूरग्रहस्तथा भीमो यमरूपो महाबलः। यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशेश्चैव तस्य श्रेयः करोत्यलम्। अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदम्। पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत्। कृमिकीटप्रतङ्गेषु चरन्तं सचराचरं गोदानं भूमिदानं च यन्नं वस्त्रं च दापयेत्। सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात्। एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम्। अस्य स्तोत्रस्य माहात्म्य राहुप्रीडा विनश्यति। रक्ताक्षो धूम्रवर्णाभू विजितारिर्महाबलः अबाहुश्चान्तिरिक्षिस्थः सराहु प्रियतां मम। श्रीकेतुस्तोत्रम्। मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतुः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम्। गुह्याद्गुह्यतमं केतुः ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पंचमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोऽष्टमस्तथा नवमः कृतिकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः
द्वादशस्तु गदायुधः द्वादशैस्ते महाक्रूराः सर्वोपद्रवकारका पर्वकाले पीडयन्ति दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रं केतुरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतु प्रसीदति कुलुप्तधान्ये विलिख्येत षट्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलख्ये च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतु च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत् दानेनानेन सुप्रीतः केतुः शातस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलस्तोत्रं शतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। श्री शनिस्तोत्रम्। ॐ शनैश्चरः स्वधाकारी छायाभूसूर्यनन्दनः मार्तण्डजो यमः शौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायागर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रियतो नरः तस्याष्टम गतोऽप्येष भवेदेकादशस्थवात् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजं प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनैस्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम्। श्रीराहुस्तोत्रम्। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहं नमस्ते सर्वभक्षाय घोररूपाय वै नमः त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः मर्त्यलोके भवान् प्रीतः संसारजनतारकः कूटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशाद्भस्मी भवन्ति क्षणमात्रकं धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः क्रूरग्रहस्तथा भीमो यमरूपो महाबलः यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशीश्चैव तस्य श्रेयः करोत्यलम् अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदं पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत् कृमिकीटप्रतङ्गेषु चरन्तं सचराचरं
गोदानं भूमिदानं च यन्नं वस्त्रं च दापयेत् सौवर्णिरोप्यदानं च कन्यादानं च तत्क्षणात् एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम् अस्य स्तोत्रस्य माहात्म्य राहुप्रीडा विनश्यति रक्ताक्षो धूम्रवर्णाभू विजितारिर्महाबलः अबाहुश्चान्तिरिक्षिस्थः स राहुप्रियतां मम। श्रीकेतुस्तोत्रम् मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतुः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम् गुह्याद्गुह्यतमं केतुः ब्रह्मणा कीर्तितं पुरा आद्यः करालवदनु द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पंचमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोष्टमस्तथा नवमः कृतिकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशेस्ते महाक्रूराः सर्वोपद्रवकारका पर्वकाले पीडयन्ति दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रम् केतुरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतु प्रसीदति कुलुप्तधान्ये विलिख्येत षड्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलख्ये च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतु च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत् दानेनानेन सुप्रीतः केतुः शातस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलस्तोत्रं शतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। श्रीशनिस्तोत्रम् ॐ शनैश्चरः स्वधाकारी छायाभूसूर्यनन्दनः मार्तण्डजो यमः शौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायागर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रियतो नरः तस्याष्टम गतोऽप्येष भवेदेकादशस्थवात् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजं प्रत्यहं प्रातरुत्थाय
यः पठेत्तु शनैस्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम्। श्रीराहुस्तोत्रम्। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहं। नमस्ते सर्वभक्षाय घोररूपाय वै नमः। त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः। मर्त्यलोके भवान् प्रीतः संसारजनतारकः। कूटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशाद्भस्मी भवन्ति क्षणमात्रकम्। धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः। क्रूरग्रहस्तथा भीमो यमरूपो महाबलः। यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशीश्चैव तस्य श्रेयः करोत्यलम्। अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदम्। पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत्। कृमिकीटप्रतङ्गेषु चरन्तं सचराचरं। गोदानं भूमिदानं च यन्नं वस्त्रं च दापयेत्। सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात्। एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम्। अस्य स्तोत्रस्य माहात्म्य राहुप्रीडा विनश्यति। रक्ताक्षो धूम्रवर्णाभू विजितारिर्महाबलः। अबाहुश्चान्तिरिक्षिस्थः सराहुप्रियतां मम। श्रीकेतुस्तोत्रम्। मुनीन्द्रसूततत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतोः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम्। गुह्याद्गुह्यतमं केतोः ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनु द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोष्टमस्तथा नवमः कृतिकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशेस्ते महाक्रूराः सर्वोपद्रवकारका पर्वकाले पीडयन्ति दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रम् केतुरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतु प्रसीदति कुलुप्तधान्ये विलिख्येत षड्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलख्ये च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतु च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत् दानेनानेन सुप्रीतः केतुः शातस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः
मूलष्टोत्तरं शतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। श्री शनि स्तोत्रम्। ॐ शनैश्चरः स्वधाकारी छायाभूसूर्यनन्दनः मार्तण्डयो यमः शौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायागर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः। एतानि शनिनामानि यः पठेत् प्रियतो नरः तस्याष्टम गतोऽप्येषा भवेदेकादशस्थवात्। शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजम्। प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनैस्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम्। श्रीराहुस्तोत्रम्। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहम् नमस्ते सर्वभक्षाय घोररूपाय वै नमः। त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः मर्त्यलोके भवान् प्रीतः संसारजनतारकः। कूटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशाद्भस्मी भवन्ति क्षणमात्रकम्। धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः क्रूरग्रहस्तथा भीमो यमरूपो महाबलः। यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशीश्चैव तस्य श्रेयः करोत्यलम्। अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदम्। पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत्। कृमिकीटप्रतङ्गेषु चरन्तं सचराचरं गोदानं भूमिदानं च यन्नं वस्त्रं च दापयेत्। सौवर्णिरोप्यदानं च कन्यादानं च तत्क्षणात्। एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम्। अस्य स्तोत्रस्य माहात्म्य दाहुपीडा विनश्यति। रक्ताक्षो धूम्रवर्णाभू विजितारिर्महाबलः अबाहुश्चान्तरिक्षिस्थः सराहु प्रियतां मम। श्रीकेतुस्तोत्रम्। मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतोः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम्। गुह्याद्गुह्यतमं केतोः ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च
धूम्रवर्णोष्टमस्तथा नवमः कृतिकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशेस्ते महाक्रूराः सर्वोपद्रवकारका पर्वकाले पीडयन्ति दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रम् केतुरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतु प्रसीदति कुलुप्तधान्ये विलिख्येत षट्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलख्ये च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतु च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत् दानेनानेन सुप्रीतः केतुः शातस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलस्तोत्रं शतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। श्री शनिस्तोत्रम्। ॐ शनैश्चरः स्वधाकारी छायाभूसूर्यनन्दनः मार्तण्डजो यमः शौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायागर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रियतो नरः तस्याष्टम गतोऽप्येषा भवेदेकादशस्थवात् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजं प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनैस्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम्। श्रीराहुस्तोत्रम्। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहं नमस्ते सर्वभक्षाय घोररूपाय वै नमः त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः मर्त्यलोके भवान् प्रीतः संसारजनतारकः कूटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशाद्भस्मी भवन्ति क्षणमात्रकम् धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः क्रूरग्रहस्तथा भीमो यमरूपो महाबलः यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशीश्चैव तस्य श्रेयः करोत्यलम् अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदम्
पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत् कृमिकीटप्रतङ्गेषु चरन्तं सचराचरं गोदानं भूमिदानं च यन्नं वस्त्रं च दापयेत् सौवर्णिरोप्यदानं च कन्यादानं च तत्क्षणात् एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम् अस्य स्तोत्रस्य माहात्म्य दाहुपीडा विनश्यति रक्ताक्षो धूम्रवर्णाभू विजितारिर्महाबलः अबाहुश्चान्तिरिक्षिस्थः सराहु प्रियतां मम। श्रीकेतुस्तोत्रम् मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतोः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम् गुह्याद्गुह्यतमं केतोः ब्रह्मणा कीर्तितं पुरा आद्यः करालवदनु द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पंचमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोष्टमस्तथा नवमः कृतिकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशेस्ते महाक्रूराः सर्वोपद्रवकारका पर्वकाले पीडयन्ति दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रं केतुरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतु प्रसीदति कुलुप्तधान्ये विलिख्येत षड्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलख्ये च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतु च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत् दानेनानेन सुप्रीतः केतुः शातस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलस्तोत्रं शतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। श्री शनिस्तोत्रम् ॐ शनैश्चरः स्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः शौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायागर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रियतो नरः तस्याष्टं गतोऽप्येष भवेदेकादशस्थवत्
शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजम् प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनैस्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम्। श्रीराहुस्तोत्रम्। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहं नमस्ते सर्वभक्षाय घोररूपाय वै नमः। त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः मर्त्यलोके भवान् प्रीतः संसारजनतारकः कूटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशाद्भस्मी भवन्ति क्षणमात्रकम् धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः क्रूरग्रहस्तथा भीमो यमरूपो महाबलः यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशीश्चैव तस्य श्रेयः करोत्यलम् अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदम् पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत् कृमिकीटप्रतङ्गेषु चरन्तं सचराचरं गोदानं भूमिदानं च यन्नं वस्त्रं च दापयेत् सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात् एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम् अस्य स्तोत्रस्य माहात्म्य दाहुप्रीडा विनश्यति रक्ताक्षो धूम्रवर्णाभू विजितारिर्महाबलः अबाहुश्चान्तिरिक्षिस्थः स राहुप्रियतां मम। श्रीकेतुस्तोत्रम्। मुनीन्द्रसूततत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतोः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम् गुह्याद्गुह्यतमं केतोः ब्रह्मणा कीर्तितं पुरा आद्यः करालवदनु द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोष्टमस्तथा नवमः कृतिकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशेस्ते महाक्रूराः सर्वोपद्रवकारका पर्वकाले पीडयन्ति दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रं केतुरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतु प्रसीदति कुलुप्तधान्ये विलिख्येत षड्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलख्ये च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतु च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां
चित्रातारे प्रदापयेत् दानेनानेन सुप्रीतः केतुः शातस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलष्टोत्तरं शतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। श्री शनिस्तोत्रम्। ॐ शनैश्चरः स्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः शौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायागर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रियतो नरः तस्याष्टम गतोऽप्येषा भवेदेकादशस्थवात् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजं प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनैस्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम्। श्रीराहुस्तोत्रम्। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहं नमस्ते सर्वभक्षाय घोररूपाय वै नमः। त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः मर्त्यलोके भवान् प्रीतः संसारजनतारकः कूटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशाद्भस्मी भवन्ति क्षणमात्रकम् धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः क्रूरग्रहस्तथा भीमो यमरूपो महाबलः यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशीश्चैव तस्य श्रेयः करोत्यलम् अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदम् पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत् कृमिकीटप्रतङ्गेषु चरन्तं सचराचरं गोदानं भूमिदानं च यन्नं वस्त्रं च दापयेत् सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात् एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम् अस्य स्तोत्रस्य माहात्म्य दाहुप्रीडा विनश्यति रक्ताक्षो धूम्रवर्णाभू विजितारिर्महाबलः अबाहुश्चान्तिरिक्षिस्थः स राहुप्रियतां मम। श्रीकेतुस्तोत्रम्। मुनीन्द्रसूततत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतोः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम् गुह्याद्गुह्यतमं केतोः ब्रह्मणा कीर्तितं पुरा आद्यः करालवदनो द्वितीयो रक्तलोचनः
तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोष्टमस्तथा नवमः कृतिकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशेस्ते महाक्रूराः सर्वोपद्रवकारका पर्वकाले पीडयन्ति दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रं केतुरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतु प्रसीदति कुलुप्तधान्ये विलिख्येत षड्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलख्ये च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतु च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत् दानेनानेन सुप्रीतः केतुः शातस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलस्तोत्रं शतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। श्री शनिस्तोत्रम्। ॐ शनैश्चरः स्वधाकारी छायाभूसूर्यनन्दनः मार्तण्डजो यमः शौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायागर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रियतो नरः तस्याष्टं गतोऽप्येष भवेदेकादशस्थवत् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजं प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनैस्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम्। श्रीराहुस्तोत्रम्। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहं नमस्ते सर्वभक्षाय घोररूपाय वै नमः त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः मर्त्यलोके भवान् प्रीतः संसारजनतारकः कूटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशाद्भस्मी भवन्ति क्षणमात्रकम् धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः क्रूरग्रहस्तथा भीमो यमरूपो महाबलः यस्य स्थाने पञ्चमेऽपि
षष्ठे चैव तृतीयके दशमेकादशीश्चैव तस्य श्रेयः करोत्यलम् अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदम् पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत् कृमिकीटप्रतङ्गेषु चरन्तं सचराचरं गोदानं भूमिदानं च यन्नं वस्त्रं च दापयेत् सौवर्णिरोप्यदानं च कन्यादानं च तत्क्षणात् एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम् अस्य स्तोत्रस्य माहात्म्य दाहुप्रीडा विनश्यति रक्ताक्षो धूम्रवर्णाभू विजितारिर्महाबलः अबाहुश्चान्तिरिक्षिस्थः स राहुप्रियतां मम श्रीकेतुस्तोत्रम् मुनीन्द्रसूततत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतोः स्तोत्रमनुत्तमम् सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम् गुह्याद्गुह्यतमं केतोः ब्रह्मणा कीर्तितं पुरा आद्यः करालवदनु द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पंचमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोष्टमस्तथा नवमः कृतिकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशेस्ते महाक्रूराः सर्वोपद्रवकारका पर्वकाले पीडयन्ति दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रं केतुरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतु प्रसीदति कुलुप्तधान्ये विलिख्येत षड्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलख्ये च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतु च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत् दानेनानेन सुप्रीतः केतुः शातस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलस्तोत्रं शतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचित् भयं भवेत्।